गुरु अष्टकम्। शरीरं स्वरूपं तथा वा कलत्रं यशच्चारुचित्रं धनं मेरुतुल्यं गुरोरङ्घ्रिपद्मे मनश्चेन लग्नं ततः किं ततः किं ततः किं ततः किम्। कलत्रं धनं पौत्रपौत्रादि सर्वं गृहं बान्धवा सर्वमेतादिजातं गुरोरङ्घ्रिपद्मे मनश्चेन लग्नं ततः किं ततः किं ततः किं ततः किम्। षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्वादिगद्यं सुपदयं करोति गुरोरङ्घ्रिपद्मे मनश्चेन लग्नं ततः किं ततः किं ततः किं ततः किम्। विदेशेषु मान्याः स्वदेशेषु धन्याः सदाचारवृत्तेषु मत्तो न चान्यः गुरोरङ्घ्रिपद्मे मनश्चेन लग्नं ततः किं ततः किं ततः किं ततः किम्। क्षमामण्डले भूपालवृन्दैः सदा सेवितं यस्य पादारविन्दं गुरोरङ्घ्रिपद्मे मनश्चेन लग्नं ततः किं ततः किं ततः किं ततः किम्। यशो मे गतं देशो दानप्रतापा जगद्वस्तु सर्वं करेयप्रसादत् गुरोरङ्घ्रिपद्मे मनश्चेन लग्नं ततः किं ततः किं ततः किं ततः किम्। न भोगेन योगेन वा वाजिराजौ न कान्ता मुखेनैव वित्तेषु चित्तं गुरोरङ्घ्रिपद्मे मनश्चेन लग्नं ततः किं ततः किं ततः किं ततः किम्। न भोगेन योगेन वा वाजिराजौ न कान्तामुखेनैव वित्तेषु चित्तं गुरोरङ्घ्रिपद्मे मनश्चेन लग्नं ततः किं ततः किं ततः किं ततः किम्। अरण्येन वासस्य गेहेन कार्ये न देहे मनोवर्तते मे त्वनौघ्यै गुरोरङ्घ्रिपद्मे मनश्चेन लग्नं ततः किं ततः किं ततः किं ततः किम्। अरण्येन वासस्य गेहेन कार्ये न देहे मनोवर्तते मे त्वनर्घ्यै गुरोरङ्घ्रिपद्मे मनश्चेन लग्नं ततः किं ततः किं ततः किं ततः किम्। गुरोरङ्घ्रिपद्मे मनश्चेन लग्नं ततः किं ततः किं ततः किं ततः किम्। गुरोरङ्घ्रिपद्मे मनश्चेन लग्नं ततः किं ततः किं ततः किं ततः किम्।